श्रीसरस्वती कवचम्। भृगुरुवाच ब्रह्मन् ब्रह्मविदां श्रेष्ठब्रह्मज्ञानविशारद सर्वज्ञ सर्वजनक सर्वपूजकपूजित सरस्वत्याश्च कवचं ब्रूहि विश्वजयं प्रभो। अयातयाममन्त्राणां समूहो यत्र संयुतः ब्रह्मोवाच शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले अतीव गोपनीयं च कल्पवृक्षसमं परम् अश्रुताद्भुतमन्त्राणां समूहैश्च समन्वितम् यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमांश्च बृहस्पतिः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः पठनात् वाग्मी कवीन्द्रो वाल्मीकिमुनिः स्वायम्भुवो मनुश्चैव यद्धृत्वा सर्वपूजिताः कणादो गौतमः कण्वः पाणिनिः शाकटायनः ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायनः स्वयं धृत्वा वेदविभागं च पुराणान्यखिलानि च चकार लीलामात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तिको देवलस्तथा जैगीषव्योऽथ जावालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिर्षः प्रजापतिः स्वयं बृहस्पतिश्छन्दो देवो रासेश्वरः प्रभुः सर्वतत्त्वपरिज्ञाने सर्वार्थेऽपि च साधने कवितासु च सर्वासु विनियोगः प्रकीर्तितः कवचम् ॐ ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु ॐ सरस्वत्यै स्वाहेति श्रोत्रं पातु निरन्तरम् ॐ श्रीं ह्रीं भारत्यै स्वाहा नेत्रयुग्मं सदावतु ॐ ह्रीं वाग्वादिन्यै स्वाहा नासां मे सर्वतोऽवतु ह्रीं विद्याधिष्ठात्रिदेव्यै स्वाहा श्रोत्रं सदावतु ॐ श्रीं ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिः सदावतु एमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु ॐ ह्रीं विद्यास्वरूपायै स्वाहा मे पातु नाभिकाम् ॐ ह्रीं ह्रीं वाण्यै स्वाहेति मम पृष्ठं सदावतु ॐ सर्ववर्णात्मिकायै पादयुग्मं सदावतु ॐ रागाधिष्ठात्रिदेव्यै सर्वाङ्गं मे सदावतु ॐ सर्वकण्ठवासिन्यै स्वाहा प्रच्यां सदावतु ॐ ह्रीं जिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु ॐ ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्यै स्वाहा सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु ॐ ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैररित्यां मे सदावतु
कविजिह्वाग्रवासिन्यै स्वाहा मां वारुणेवतु। ॐ सदंविकायै स्वाहा वायव्ये मां सदावतु। ॐ गद्यपद्यवासिन्यै स्वाहा मामुत्तरेवतु। ॐ सर्वशास्त्रवासिन्यै स्वाहैशान्यां सदावतु। ॐ ह्रीं सर्वपूजितायै स्वाहा चोर्ध्वं सदावतु। ॐ ह्रीं पुस्तकवासिन्यै स्वाहाथो मां सदावतु। ॐ ग्रन्थबीजरूपायै स्वाहा मां सर्वतोऽवतु। इति ते कथितं विप्रसर्वमन्त्रौघविग्रहम्। इदं विश्वजयन्नाम कवचं ब्रह्मरूपकम्। पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धमादने। तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवद्वस्त्रालङ्कारचन्दनैः। प्रणम्य दण्डवद्भूमौ कवचं धारयेत्सुधीः। 5 लक्षजपेनैव सिद्धं तु कवचं भवेत्। यदि स्यात् सिद्धकवचो बृहस्पतिसमो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयी भवेत्। शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः। इदं ते काण्वशाखोक्तं कथितं कवचं मुने। स्तोत्रं पूजाविधानं च ध्यानं वै वन्दनं तथा। इति श्रीसरस्वती कवचम्।